ஸ்ரீமாத்ரே நமஹ. இந்த காலத்துல எல்லாருக்குமே ப்ராப்ளம்ஸ் இருக்கு. அம்பாள் ரொம்ப கருணை உள்ளவள். அதனால்தான் லலிதா சஹஸ்ரநாமம் அப்படின்ட்டு ஒரு சஹஸ்ரநாமத்தை கொடுத்தாங்க நம்மளுக்கு. நம்மளுக்கு இந்த மாதிரி ப்ராப்ளம் இருக்கிறப்போ ஒரு ஸ்பெஷல் முறையில் அதை படிக்கணும். அது பேர் தான் சம்புட்டீகரணம் அப்படின்ட்டு. உதாரணத்துக்கு எனக்கு வேலை இல்லைன்னு நினச்சிக்கோங்க. அந்த வேலை இல்லாத போனால் மாஹீஸ்வரி மகாதேவி மகாலட்சுமி மிருடப்பிரியா அந்த லைனை ஒவ்வொரு லைனுக்கும் முன்னாடியும் பின்னாடியும் போட்டு படிக்கணும். நீங்க பண்ண வேண்டியது ரொம்ப சிம்பிள். கையில குங்குமம் எடுத்துக்கணும். அந்த குங்குமத்தை ஒரு ஃபோட்டோவுக்கோ, ஒரு விக்கிரகத்துக்கோ, ஒரு யந்திரத்துக்கோ கையில இப்படி குங்குமத்தை புடிச்சுண்டு, இந்த மிருகமுத்திரையில குங்குமத்தை எடுத்துட்டு எவ்வளோ எடுத்தீங்களோ அப்படியே போட்டுடணும். இந்த இப்படி தள்ளுறது, நகத்தை வச்சுண்டு, இப்படி இப்படி கையை கிளீன் பண்ணுறது இதெல்லாம் ரொம்ப தப்பு. பண்ணக்கூடாது. இதை எடுத்து அம்பாள் பாதத்து மேல போட்டு 1½ மணி நேரம் பிடிக்கும் இந்த ஃபைல் கேட்கறதுக்கு. பொறுமையா, பக்தியோட, ஸ்ரத்தையோட அப்பப்போ போட்டா போதும். குப்பை குப்பையா அள்ளி போட வேண்டிய அவசியமே இல்லை. கடைசியில் அந்த குங்குமத்தை எடுத்து நெற்றியில் எடுத்துன்னா அதான் பிரசாதம். இப்படி 100 நாள் பண்ணணும். இப்படி பண்ணா நிறைய பேருக்கு இதெல்லாம் சொல்லியிருந்தோம். நிறைய பேருக்கு பலன் கிடைத்தது. எல்லாத்துக்குமே பக்தி, ஸ்ரத்த, நம்பிக்கை இந்த 3 இருக்கணும். எல்லாருமே இந்த ஆடியோ கேட்டுண்டு முறைப்படி அந்த பூஜை பண்ணி பலன் அடையணும்ட்டு அம்பாளை வேண்டிக்கிறோம். ஸ்ரீமாத்ரே நமஹ. मराळी मन्दगमना महालावण्यसेवदिः श्रीमाता श्रीमहाराज्ञी श्रीमत्सिंहासनेश्वरी मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः चिदग्निकुण्डसम्भूता देवकार्यसमुद्यता मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः उद्यद्भानुसहस्राभा चतुर्बाहुसमन्विता मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः रागस्वरूपपाषाढ्या क्रोधाकाराङ्कुशोज्ज्वला मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः मनोरूपेक्षु कोदण्ड पञ्चतन्मात्रसायका मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः निजारुणप्रभापूरमज्जद्ब्रह्माण्डमण्डला मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः चम्पकाशोकपुन्नागसौगन्धिकलसक्कचा मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः कुरुविन्दमणिश्रेणी कनत्कोटीरमण्डिता मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः मुखचन्द्रकळङ्काभा मृगनाभिविशेषका मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः वदनस्मरमाङ्गल्य गृहतोरणचिल्लिका मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः वक्त्रलक्ष्मी परिवाह चलन्मीनाभलोचना मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः नवचम्पकपुष्पाभा नासादण्डविराजिता मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः ताराकान्तितिरस्कारिणासाभरणभासुरा
वराणी मन्दगमना महालावण्यसेवदिः वराणी मन्दगमना महालावण्यसेवदिः कदम्बमञ्जरी क्लुप्तः कर्णपूरमनोहरा वराणी मन्दगमना महालावण्यसेवदिः वराणी मन्दगमना महालावण्यसेवदिः ताटङ्कयुगलीभूततपनोडुपमण्डला वराणी मन्दगमना महालावण्यसेवदिः वराणी मन्दगमना महालावण्यसेवदिः पद्मरागचिरादच्च परिभाविकपोलभूः वराणी मन्दगमना महालावण्यसेवदिः वराणी मन्दगमना महालावण्यसेवदिः नवविद्रुमबिम्बश्रीन्यक्कारिरदनच्छदा वराणी मन्दगमना महालावण्यसेवदिः वराणी मन्दगमना महालावण्यसेवदिः शुद्धविद्याङ्कुराकारा द्विजपङ्क्तिद्वयोज्ज्वला वराणी मन्दगमना महालावण्यसेवदिः वराणी मन्दगमना महालावण्यसेवदिः कर्पूरवीटिकामोदः समाकर्षद्दिगन्तरा वराणी मन्दगमना महालावण्यसेवदिः वराणी मन्दगमना महालावण्यसेवदिः निजसल्लापमाधुर्यविनिर्भत्सितकच्छपी वराणी मन्दगमना महालावण्यसेवदिः वराणी मन्दगमना महालावण्यसेवदिः मन्दस्मितप्रभापूरमज्जत्कामे समानसा वराणी मन्दगमना महालावण्यसेवदिः वराणी मन्दगमना महालावण्यसेवदिः अनाकलितसादृश्या चुबुकश्रीविराजिता वराणी मन्दगमना महालावण्यसेवदिः वराणी मन्दगमना महालावण्यसेवदिः कामे सबद्धमाङ्गल्यसूत्रशोभितकन्धरा वराणी मन्दगमना महालावण्यसेवदिः वराणी मन्दगमना महालावण्यसेवदिः कनकाङ्गदकेयूरकमनीयभुजान्विता वराणी मन्दगमना महालावण्यसेवदिः वराणी मन्दगमना महालावण्यसेवदिः रत्नग्रैवेयचिन्ताकलोलमुक्ताफलान्विता वराणी मन्दगमना महालावण्यसेवदिः वराणी मन्दगमना महालावण्यसेवदिः कामेश्वरप्रेमरत्नमणिप्रतिपणस्तनी वराणी मन्दगमना महालावण्यसेवदिः वराणी मन्दगमना महालावण्यसेवदिः नाभ्यालवालरोमालिलतापलकुजद्वयी वराणी मन्दगमना महालावण्यसेवदिः वराणी मन्दगमना महालावण्यसेवदिः लक्षरोमलताधारता समुन्नेयमध्यमा वराणी मन्दगमना महालावण्यसेवदिः वराणी मन्दगमना महालावण्यसेवदिः स्तनभारदलन्मध्या पट्टबन्धवलित्रया वराणी मन्दगमना महालावण्यसेवदिः वराणी मन्दगमना महालावण्यसेवदिः अरुणारुणकौसुम्भवस्त्रभास्वत्कटितटी वराणी मन्दगमना महालावण्यसेवदिः वराणी मन्दगमना महालावण्यसेवदिः रत्नकिङ्किनिकारम्यरसनादामभूषिता वराणी मन्दगमना महालावण्यसेवदिः वराणी मन्दगमना महालावण्यसेवदिः कामे सज्ञातसौभाग्यमार्दवोरुद्वयान्विता वराणी मन्दगमना महालावण्यसेवदिः वराणी मन्दगमना महालावण्यसेवदिः माणिक्यमकुटाकार जानुद्वयविराजिता वराणी मन्दगमना महालावण्यसेवदिः
वराणीमन्दगमना महालावण्यसेवतिः इन्द्रगोपपरीक्षिप्तस्परतूणा भजङ्गिका वराणीमन्दगमना महालावण्यसेवतिः वराणीमन्दगमना महालावण्यसेवतिः गूढगुल्फाकुर्मपृष्ठज्यगिष्टप्रपदान्विता वराणीमन्दगमना महालावण्यसेवतिः वराणीमन्दगमना महालावण्यसेवतिः नखदीधिति सञ्चन्न नमज्जनतमो गुणा वराणीमन्दगमना महालावण्यसेवतिः वराणीमन्दगमना महालावण्यसेवतिः पदद्वयप्रभाजालपराकृतसरोरुहा वराणीमन्दगमना महालावण्यसेवतिः वराणीमन्दगमना महालावण्यसेवतिः सिञ्जानमणिमञ्जीरमण्डितश्रीपदाम्बुजा वराणीमन्दगमना महालावण्यसेवतिः वराणीमन्दगमना महालावण्यसेवतिः वराणीमन्दगमना महालावण्यसेवतिः वराणीमन्दगमना महालावण्यसेवतिः वराणीमन्दगमना महालावण्यसेवतिः सर्वारुणानवद्याङ्गी सर्वाभरणभूषिता वराणीमन्दगमना महालावण्यसेवतिः वराणीमन्दगमना महालावण्यसेवतिः शिवकामेश्वराङ्कस्था शिवा स्वाधीनवल्लभा वराणीमन्दगमना महालावण्यसेवतिः वराणीमन्दगमना महालावण्यसेवतिः सुमेरुशृङ्गमध्यस्था श्रीमन्नगरनायिका वराणीमन्दगमना महालावण्यसेवतिः वराणीमन्दगमना महालावण्यसेवतिः चिन्तामणिगृहान्तस्था पञ्चब्रह्मासनस्थिता वराणीमन्दगमना महालावण्यसेवतिः वराणीमन्दगमना महालावण्यसेवतिः महापद्माटवी संस्था कदम्बवनवासिनी वराणीमन्दगमना महालावण्यसेवतिः वराणीमन्दगमना महालावण्यसेवतिः सुधासागरमध्यस्था कामाक्षी कामदायिनी वराणीमन्दगमना महालावण्यसेवतिः वराणीमन्दगमना महालावण्यसेवतिः देवर्षिगणसङ्घातस्तूयमानात्मवैभवा वराणीमन्दगमना महालावण्यसेवतिः वराणीमन्दगमना महालावण्यसेवतिः भण्डासुरवधोद्युक्ता शक्तिसेना समन्विता वराणीमन्दगमना महालावण्यसेवतिः वराणीमन्दगमना महालावण्यसेवतिः सम्पत्करी समारूढः सिन्धुरव्रजसेविता वराणीमन्दगमना महालावण्यसेवतिः वराणीमन्दगमना महालावण्यसेवतिः अश्वारूढाधिष्ठिता सकोटिकोटिभिरावृता वराणीमन्दगमना महालावण्यसेवतिः वराणीमन्दगमना महालावण्यसेवतिः चक्रराजरधारूढः सर्वायुधपरिष्कृता वराणीमन्दगमना महालावण्यसेवतिः वराणीमन्दगमना महालावण्यसेवतिः गेयचक्ररथारूढमन्त्रिणी परिसेविता वराणीमन्दगमना महालावण्यसेवतिः वराणीमन्दगमना महालावण्यसेवतिः किरिचक्ररथारूढा दण्डनाथा पुरस्कृता वराणीमन्दगमना महालावण्यसेवतिः वराणीमन्दगमना महालावण्यसेवतिः ज्वालामालिनिकाक्षिप्तमग्निप्राकारमध्यगा वराणीमन्दगमना महालावण्यसेवतिः वराणीमन्दगमना महालावण्यसेवतिः
भण्डसैन्यवधोद्युक्तः शक्तिविक्रमहर्षिता वराणीमन्दगमना महालावण्यसेवदिः वराणीमन्दगमना महालावण्यसेवदिः नित्या पराक्रमाटोपनिरीक्षणसमुत्सुका वराणीमन्दगमना महालावण्यसेवदिः वराणीमन्दगमना महालावण्यसेवदिः भण्डपुत्रवधोद्युक्तबाला विक्रमनन्दिता वराणीमन्दगमना महालावण्यसेवदिः वराणीमन्दगमना महालावण्यसेवदिः मन्त्रिण्यम्बा विरचितविषङ्गवधतोषिता वराणीमन्दगमना महालावण्यसेवदिः वराणीमन्दगमना महालावण्यसेवदिः विशुक्रप्राणहरणवाराही वीरनिन्दिता वराणीमन्दगमना महालावण्यसेवदिः वराणीमन्दगमना महालावण्यसेवदिः कामेश्वरमुखालोककल्पितश्रीगणेश्वरा वराणीमन्दगमना महालावण्यसेवदिः वराणीमन्दगमना महालावण्यसेवदिः महागणेशनिर्भिन्ना विघ्नयन्त्रप्रहक्षिता वराणीमन्दगमना महालावण्यसेवदिः वराणीमन्दगमना महालावण्यसेवदिः भण्डासुरेन्द्रनिर्मुक्ता शस्त्रप्रत्यस्त्रवर्षिणी वराणीमन्दगमना महालावण्यसेवदिः वराणीमन्दगमना महालावण्यसेवदिः कराङ्गुलिनखोत्पन्ननारायणदशाकृतिः वराणीमन्दगमना महालावण्यसेवदिः वराणीमन्दगमना महालावण्यसेवदिः महापाशुपतास्त्राग्निनिग्धग्धासुरसैनिका वराणीमन्दगमना महालावण्यसेवदिः वराणीमन्दगमना महालावण्यसेवदिः कामेश्वरास्त्रनिग्धग्धस्सभण्डासुरशून्यका वराणीमन्दगमना महालावण्यसेवदिः वराणीमन्दगमना महालावण्यसेवदिः ब्रह्मोपेन्द्रमहेन्द्रादिदेवसंस्तुतवैभवा वराणीमन्दगमना महालावण्यसेवदिः वराणीमन्दगमना महालावण्यसेवदिः हरनेत्राग्निसन्धग्धकामसञ्जीवनौषधिः वराणीमन्दगमना महालावण्यसेवदिः वराणीमन्दगमना महालावण्यसेवदिः श्रीमद्वाग्भवकूटैकस्वरूपमुखपङ्कजा वराणीमन्दगमना महालावण्यसेवदिः वराणीमन्दगमना महालावण्यसेवदिः कण्ठादकटिपर्यन्तमध्यकूटस्वरूपिणी वराणीमन्दगमना महालावण्यसेवदिः वराणीमन्दगमना महालावण्यसेवदिः शक्तिकूटैकतापन्नकक्ष्यतो भागधारिणी वराणीमन्दगमना महालावण्यसेवदिः वराणीमन्दगमना महालावण्यसेवदिः मूलमन्त्रात्मिका मूलकूटत्रयकळेबरा वराणीमन्दगमना महालावण्यसेवदिः वराणीमन्दगमना महालावण्यसेवदिः कुलामृतैकरसिका कुलसङ्केतपालिनी वराणीमन्दगमना महालावण्यसेवदिः वराणीमन्दगमना महालावण्यसेवदिः कुलाङ्गना कुलान्तस्था कौलिनी कुलयोगिनी वराणीमन्दगमना महालावण्यसेवदिः वराणीमन्दगमना महालावण्यसेवदिः अकुला समयान्तस्था समयाचारतत्परा वराणीमन्दगमना महालावण्यसेवदिः वराणीमन्दगमना महालावण्यसेवदिः
मूलाधारैकनिलया ब्रह्मग्रन्थिविभेदिनी मराळीमन्दगमना महालावण्यसेवदिः मराळीमन्दगमना महालावण्यसेवदिः मणिपूरान्तरुदिता विष्णुग्रन्थिविभेदिनी मराळीमन्दगमना महालावण्यसेवदिः मराळीमन्दगमना महालावण्यसेवदिः आज्ञाचक्रान्तराळस्था रुद्रग्रन्थिविभेदिनी मराळीमन्दगमना महालावण्यसेवदिः मराळीमन्दगमना महालावण्यसेवदिः सहस्राराम्भुजारूढा सुधासाराभिवर्षिणी मराळीमन्दगमना महालावण्यसेवदिः मराळीमन्दगमना महालावण्यसेवदिः तटिल्लता समर्षिः षट्चक्रोपरिसंस्थिता मराळीमन्दगमना महालावण्यसेवदिः मराळीमन्दगमना महालावण्यसेवदिः महाशक्तिः कुण्डलिनी विसतन्तु तनीयसी मराळीमन्दगमना महालावण्यसेवदिः मराळीमन्दगमना महालावण्यसेवदिः भवानी भावनागम्या भवारण्यकुठारिका मराळीमन्दगमना महालावण्यसेवदिः मराळीमन्दगमना महालावण्यसेवदिः भद्रप्रिया भद्रमूर्ति भक्तसौभाग्यदायिनी मराळीमन्दगमना महालावण्यसेवदिः मराळीमन्दगमना महालावण्यसेवदिः भक्तिप्रिया भक्तिगम्या भक्तिवस्या भयापहा मराळीमन्दगमना महालावण्यसेवदिः मराळीमन्दगमना महालावण्यसेवदिः शाम्भवी शारदाराध्या सर्वाणि शर्मदायिनी मराळीमन्दगमना महालावण्यसेवदिः मराळीमन्दगमना महालावण्यसेवदिः शाङ्करी श्रीकरी साध्वी शरच्चन्द्रनिभानना मराळीमन्दगमना महालावण्यसेवदिः मराळीमन्दगमना महालावण्यसेवदिः शातोदरी शान्तिमती निराधारा निरञ्जना मराळीमन्दगमना महालावण्यसेवदिः मराळीमन्दगमना महालावण्यसेवदिः निर्लेपा निर्मला नित्या निराकारा निराकुला मराळीमन्दगमना महालावण्यसेवदिः मराळीमन्दगमना महालावण्यसेवदिः निर्गुणा निष्कला शान्ता निष्कामा निर्पप्लवा मराळीमन्दगमना महालावण्यसेवदिः मराळीमन्दगमना महालावण्यसेवदिः नित्यमुक्ता निर्विकारा निप्रपञ्चा निराश्रया मराळीमन्दगमना महालावण्यसेवदिः मराळीमन्दगमना महालावण्यसेवदिः नित्यशुद्धा नित्यबुद्धा निरवद्या निरन्तरा मराळीमन्दगमना महालावण्यसेवदिः मराळीमन्दगमना महालावण्यसेवदिः निष्कारणा निष्कलङ्का निरुपाधिर्निरीश्वरा मराळीमन्दगमना महालावण्यसेवदिः मराळीमन्दगमना महालावण्यसेवदिः नीरागारागमदनी निर्मदामदनासिनी मराळीमन्दगमना महालावण्यसेवदिः मराळीमन्दगमना महालावण्यसेवदिः निश्चिन्ता निरहङ्कारा निर्मोहा मोहनासिनी मराळीमन्दगमना महालावण्यसेवदिः मराळीमन्दगमना महालावण्यसेवदिः निर्ममा ममता हन्त्री निष्पापा पापनासिनी मराळीमन्दगमना महालावण्यसेवदिः मराळीमन्दगमना महालावण्यसेवदिः निष्क्रोधा
क्रोधशमनी निर्लोभालोभनाशिनी वराणी मन्दगमना महालावण्यसेवदिः वराणी मन्दगमना महालावण्यसेवदिः निःसंशया संशयग्नी निर्भवा भवनाशिनी वराणी मन्दगमना महालावण्यसेवदिः वराणी मन्दगमना महालावण्यसेवदिः निर्विकल्पा निराबाधा निर्भेदा वेदनाशिनी वराणी मन्दगमना महालावण्यसेवदिः वराणी मन्दगमना महालावण्यसेवदिः निर्नासा मृत्युमदनी निष्क्रिया निष्परिग्रहा वराणी मन्दगमना महालावण्यसेवदिः वराणी मन्दगमना महालावण्यसेवदिः निस्तुला नीलचिकुरा निरपाया निरत्यया वराणी मन्दगमना महालावण्यसेवदिः वराणी मन्दगमना महालावण्यसेवदिः दुर्लभा दुर्गमा दुर्गा दुःखहन्त्री सुखप्रदा वराणी मन्दगमना महालावण्यसेवदिः वराणी मन्दगमना महालावण्यसेवदिः दुष्टदूरा दुराचारशमनी दोषवज्जिता वराणी मन्दगमना महालावण्यसेवदिः वराणी मन्दगमना महालावण्यसेवदिः सर्वज्ञा सान्द्रकरुणा समानाधिकवज्जिता वराणी मन्दगमना महालावण्यसेवदिः वराणी मन्दगमना महालावण्यसेवदिः सर्वशक्तिमयी सर्वमङ्गला सद्गतिप्रदा वराणी मन्दगमना महालावण्यसेवदिः वराणी मन्दगमना महालावण्यसेवदिः सर्वेश्वरी सर्वमयी सर्वमन्त्रस्वरूपिणी वराणी मन्दगमना महालावण्यसेवदिः वराणी मन्दगमना महालावण्यसेवदिः सर्वयन्त्रात्मिका सर्वतन्त्ररूपा मनोन्मनी वराणी मन्दगमना महालावण्यसेवदिः वराणी मन्दगमना महालावण्यसेवदिः माहेश्वरी महादेवी महालक्ष्मीर्मृडप्रिया वराणी मन्दगमना महालावण्यसेवदिः वराणी मन्दगमना महालावण्यसेवदिः महारूपा महापूज्या महापातकनाशिनी वराणी मन्दगमना महालावण्यसेवदिः वराणी मन्दगमना महालावण्यसेवदिः महामाया महासत्त्वा महाशक्तिर्महारतिः वराणी मन्दगमना महालावण्यसेवदिः वराणी मन्दगमना महालावण्यसेवदिः महाभोगा महेश्वर्या महावीर्या महाबला वराणी मन्दगमना महालावण्यसेवदिः वराणी मन्दगमना महालावण्यसेवदिः महाबुद्धिर्महासिद्धिर्महायोगीश्वरेश्वरी वराणी मन्दगमना महालावण्यसेवदिः वराणी मन्दगमना महालावण्यसेवदिः महातन्त्रा महामन्त्रा महायन्त्रा महासना वराणी मन्दगमना महालावण्यसेवदिः वराणी मन्दगमना महालावण्यसेवदिः महायागक्रमाराध्या महाभैरवपूजिता वराणी मन्दगमना महालावण्यसेवदिः वराणी मन्दगमना महालावण्यसेवदिः महेश्वर महाकल्प महाताण्डवसाक्षिणी वराणी मन्दगमना महालावण्यसेवदिः वराणी मन्दगमना महालावण्यसेवदिः महाकामेश महिषी महात्रिपुरसुन्दरी
सहोदरी मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः चतुष्षष्टि उपचाराढ्या चतुष्षष्टिकलामयी मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः महाचतुष्षष्टिकोटियोगिनी गणसेविता मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः मनुविद्याचन्द्रविद्या चन्द्रमण्डलमध्यगा मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः चारुरूपा चारुहासा चारुचन्द्रकलाधरा मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः चराचरजगन्नाथा चक्रराजनिकेतना मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः पार्वती पद्मनयना पद्मरागसमप्रभा मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः पञ्चप्रेतासनासीना पञ्चब्रह्मस्वरूपिणी मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः चिन्मयी परमानन्दा विज्ञानगणरूपिणी मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः ध्यानध्यातृधेयरूपा धर्माधर्मविवर्जिता मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः विश्वरूपा जागरणी स्वपन्ती तैजसात्मिका मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः सुप्ता प्राज्ञापिका तुर्या सर्वावस्था विवर्जिता मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः सृष्टिकर्त्री ब्रह्मरूपा गोप्त्री गोविन्दरूपिणी मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः संहारिणी रुद्ररूपा तिरोधानकरीश्वरी मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः सदाशिवानुग्रहदा पञ्चकृत्यपरायणा मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः भानुमण्डलमध्यस्था भैरवी भगमालिनी मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः पद्मासना भगवती पद्मनाभसहोदरी मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः उन्मेषनिमिषोत्पन्न विपन्न भुवनावलिः मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः सहस्रशीर्षवदना सहस्राक्षी सहस्रपात् मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः आब्रह्मकीटजननी वर्णाश्रमविधायिनी मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः निजाज्ञारूपनिगमा पुण्या पुण्यफलप्रदा मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना
वराळीमन्दगमना महालावण्यसेवदिः वराळीमन्दगमना महालावण्यसेवदिः सकलागमसन्दोह सुक्षितम्पुटमौक्तिका वराळीमन्दगमना महालावण्यसेवदिः वराळीमन्दगमना महालावण्यसेवदिः पुरुषार्थप्रदा पूर्णा भोगिनी भुवनेश्वरी वराळीमन्दगमना महालावण्यसेवदिः वराळीमन्दगमना महालावण्यसेवदिः अम्बिकानादिनिधना हरिब्रह्मेन्द्रसेविता वराळीमन्दगमना महालावण्यसेवदिः वराळीमन्दगमना महालावण्यसेवदिः नारायणी नादरूपा नामरूपा विभज्जिता वराळीमन्दगमना महालावण्यसेवदिः वराळीमन्दगमना महालावण्यसेवदिः ह्रीङ्कारी ह्रीमती हृद्या हेयोपादेयवज्जिता वराळीमन्दगमना महालावण्यसेवदिः वराळीमन्दगमना महालावण्यसेवदिः राजराजार्चिता राज्ञी रम्या राजीवलोचना वराळीमन्दगमना महालावण्यसेवदिः वराळीमन्दगमना महालावण्यसेवदिः रञ्जनी रमणीरस्या रणत्किङ्किरिमेखला वराळीमन्दगमना महालावण्यसेवदिः वराळीमन्दगमना महालावण्यसेवदिः रमा राखेन्दवदना रतिरूपा रतिप्रिया वराळीमन्दगमना महालावण्यसेवदिः वराळीमन्दगमना महालावण्यसेवदिः रक्षाकरी राक्षसग्नी रामा रमणलम्पटा वराळीमन्दगमना महालावण्यसेवदिः वराळीमन्दगमना महालावण्यसेवदिः काम्या कामकलारूपा कदम्बकुसुमप्रिया वराळीमन्दगमना महालावण्यसेवदिः वराळीमन्दगमना महालावण्यसेवदिः कल्याणी जगती कन्दा करुणारससागरा वराळीमन्दगमना महालावण्यसेवदिः वराळीमन्दगमना महालावण्यसेवदिः कलावती कलालापा कान्ता कादम्बरी प्रिया वराळीमन्दगमना महालावण्यसेवदिः वराळीमन्दगमना महालावण्यसेवदिः वरदा वामनयना वारुणी मदविह्वला वराळीमन्दगमना महालावण्यसेवदिः वराळीमन्दगमना महालावण्यसेवदिः विश्वाधिका वेदवेद्या विन्ध्याचलनिवासिनी वराळीमन्दगमना महालावण्यसेवदिः वराळीमन्दगमना महालावण्यसेवदिः विधात्री वेदजननी विष्णुमायाविलासिनी वराळीमन्दगमना महालावण्यसेवदिः वराळीमन्दगमना महालावण्यसेवदिः क्षेत्रस्वरूपा क्षेत्रेसी क्षेत्रक्षेत्रज्ञपालिनी वराळीमन्दगमना महालावण्यसेवदिः वराळीमन्दगमना महालावण्यसेवदिः क्षयवृद्धिविनिर्मुक्ता क्षेत्रपालसमच्चिता वराळीमन्दगमना महालावण्यसेवदिः वराळीमन्दगमना महालावण्यसेवदिः विजया विमला वन्द्या वन्दारजनवत्सला वराळीमन्दगमना महालावण्यसेवदिः वराळीमन्दगमना महालावण्यसेवदिः वाग्वादिनी वामकेशी वह्निमण्डलवासिनी वराळीमन्दगमना महालावण्यसेवदिः वराळीमन्दगमना महालावण्यसेवदिः भक्तिमत्कल्पलतिका पशुपाशविमोचनी वराळीमन्दगमना महालावण्यसेवदिः वराळीमन्दगमना महालावण्यसेवदिः
संवृता शेषपाषण्डा सदाचारप्रवर्तिका मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः तापत्रयाग्निसन्तप्तः समाह्लादनचन्द्रिका मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः तरुणीतापसाराध्या तनुमध्यातमोपः मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः चितिस्तत्पदलक्ष्यार्था चिदेकरसरूपिणी मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः स्वात्मानन्दलवीभूत ब्रह्माद्यानन्दसन्ततिः मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः पराप्रत्यक्तिरूपा पश्यन्ती परदेवता मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः मध्यमा वैखरीरूपा भक्तमानसहंसिका मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः कामेश्वरप्राणनाडी कृतज्ञा कामपूजिता मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः शृङ्गाररससम्पूर्णा जयाजानन्दरस्थिता मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः ओढ्यानपीठनिलया बिन्दुमण्डलवासिनी मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः रहो यागक्रमाराध्या रहस्तर्पणतर्पिता मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः सद्यप्रसादिनी विश्वसाक्षिणी साक्ष्यवज्जिता मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः षडङ्गदेवतायुक्ता षड्गुण्यपरिपूरिता मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः नित्यक्लिन्ना निरुपमा निर्वाणसुखदायिनी मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः नित्या षोडशिकारूपा श्रीकण्ठार्धशरीरिणी मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः प्रभावती प्रभारूपा प्रसिद्धा परमेश्वरी मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः मूलप्रकृति अव्यक्ता व्यक्ताव्यक्तस्वरूपिणी मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः व्यापिनी विविधाकारा विद्यास्वरूपिणी मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः महाकामे सनयन कुमुदाह्लादकौमुदी मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः भक्तहार्दतमो भेदभानुमद्भानुसन्ततिः मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः शिवदूती शिवाराध्या शिवमूर्तिः शिवङ्करी
वराळी मन्दगमना महालावण्यसेवदिः वराळी मन्दगमना महालावण्यसेवदिः शिवप्रिया शिवपरा शिष्टेष्टा शिष्टपूजिता वराळी मन्दगमना महालावण्यसेवदिः वराळी मन्दगमना महालावण्यसेवदिः अप्रमेया सुप्रकाशा मनोवाचामगोचरा वराळी मन्दगमना महालावण्यसेवदिः वराळी मन्दगमना महालावण्यसेवदिः चिच्शक्तिचेतनारूपा जडशक्तिजडात्मिका वराळी मन्दगमना महालावण्यसेवदिः वराळी मन्दगमना महालावण्यसेवदिः गायत्री व्याहृतिः सन्ध्या द्विजबृन्दनिषेविता वराळी मन्दगमना महालावण्यसेवदिः वराळी मन्दगमना महालावण्यसेवदिः तत्त्वासना तत्त्वमयी पञ्चकोशान्तरस्थिता वराळी मन्दगमना महालावण्यसेवदिः वराळी मन्दगमना महालावण्यसेवदिः निस्सीममहिमा नित्ययौवनामदशालिनी वराळी मन्दगमना महालावण्यसेवदिः वराळी मन्दगमना महालावण्यसेवदिः मदघूर्णितरक्ताक्षी मदपाटलगण्डभूः वराळी मन्दगमना महालावण्यसेवदिः वराळी मन्दगमना महालावण्यसेवदिः चन्दनद्रवदिग्धाङ्गी चाम्पेयकुसुमप्रिया वराळी मन्दगमना महालावण्यसेवदिः वराळी मन्दगमना महालावण्यसेवदिः कुशला कोमलाकारा कुरुकुल्लाकुलेश्वरी वराळी मन्दगमना महालावण्यसेवदिः वराळी मन्दगमना महालावण्यसेवदिः कुलकुण्डालया कौलमार्गतत्परसेविता वराळी मन्दगमना महालावण्यसेवदिः वराळी मन्दगमना महालावण्यसेवदिः कुमारगणनाथाम्बा तुष्टिपुष्टिर्मतिधृतिः वराळी मन्दगमना महालावण्यसेवदिः वराळी मन्दगमना महालावण्यसेवदिः शान्तिस्वस्तिमते कान्तिर्नन्दिनी विघ्ननाशिनी वराळी मन्दगमना महालावण्यसेवदिः वराळी मन्दगमना महालावण्यसेवदिः तेजोवती त्रिनयना लोलाक्षी कामरूपिणी वराळी मन्दगमना महालावण्यसेवदिः वराळी मन्दगमना महालावण्यसेवदिः मालिनी हंसिनी माता मलयाचलवासिनी वराळी मन्दगमना महालावण्यसेवदिः वराळी मन्दगमना महालावण्यसेवदिः सुमुखी नलिनी शुभ्रू शोभना सुरनायिका वराळी मन्दगमना महालावण्यसेवदिः वराळी मन्दगमना महालावण्यसेवदिः कालकण्ठी कान्तिमती क्षोभिनी सूक्ष्मरूपिणी वराळी मन्दगमना महालावण्यसेवदिः वराळी मन्दगमना महालावण्यसेवदिः वज्रेश्वरी वामदेवी वयोवस्था विभज्जिता वराळी मन्दगमना महालावण्यसेवदिः वराळी मन्दगमना महालावण्यसेवदिः सिद्धेश्वरी सिद्धविद्या सिद्धमाता यशस्विनी वराळी मन्दगमना महालावण्यसेवदिः वराळी मन्दगमना महालावण्यसेवदिः विशुद्धिचक्रनिलया रक्तवर्णातिलोचना वराळी मन्दगमना महालावण्यसेवदिः वराळी मन्दगमना महालावण्यसेवदिः खट्वाङ्गादिप्रहरणा वदनैकसमन्विता वराळी मन्दगमना महालावण्यसेवदिः वराळी मन्दगमना महालावण्यसेवदिः पायसान्नप्रिया त्वक्स्था पशुलोकभयङ्करी वराळी मन्दगमना महालावण्यसेवदिः
वराणी मन्दगमना महालावण्यसेवतिः अमृतादिमहाशक्तिः संवृता डाकिनीश्वरी वराणी मन्दगमना महालावण्यसेवतिः वराणी मन्दगमना महालावण्यसेवतिः अनाहताब्दिनिलया श्यामा भावदनद्वया वराणी मन्दगमना महालावण्यसेवतिः वराणी मन्दगमना महालावण्यसेवतिः दंष्ट्रोज्ज्वला अक्षमालादिधरा रुधिरसंस्थिता वराणी मन्दगमना महालावण्यसेवतिः वराणी मन्दगमना महालावण्यसेवतिः कालरात्र्यादिशक्त्यौगवृता स्निग्धौदनप्रिया वराणी मन्दगमना महालावण्यसेवतिः वराणी मन्दगमना महालावण्यसेवतिः महावीरेन्द्रवरदा राकिण्यम्बा स्वरूपिणी वराणी मन्दगमना महालावण्यसेवतिः वराणी मन्दगमना महालावण्यसेवतिः मणिपूराब्दिनिलया वदनत्रयसंयुता वराणी मन्दगमना महालावण्यसेवतिः वराणी मन्दगमना महालावण्यसेवतिः वज्रादिकायुधोपेता डामर्यादिभिरावृता वराणी मन्दगमना महालावण्यसेवतिः वराणी मन्दगमना महालावण्यसेवतिः रक्तवर्णा मांसनिष्ठा गुणान्न प्रीतमानसा वराणी मन्दगमना महालावण्यसेवतिः वराणी मन्दगमना महालावण्यसेवतिः समस्तभक्तसुखदा लाकिन्यम्बा स्वरूपिणी वराणी मन्दगमना महालावण्यसेवतिः वराणी मन्दगमना महालावण्यसेवतिः स्वादिष्ठानाम्बुजगता चतुर्वक्त्रमनोहरा वराणी मन्दगमना महालावण्यसेवतिः वराणी मन्दगमना महालावण्यसेवतिः शूलाध्यायुधसम्पन्ना पीतवर्णा अतिगर्विता वराणी मन्दगमना महालावण्यसेवतिः वराणी मन्दगमना महालावण्यसेवतिः मेधोनिष्ठा मधुप्रीता वन्दिन्यादिसमन्विता वराणी मन्दगमना महालावण्यसेवतिः वराणी मन्दगमना महालावण्यसेवतिः दध्यन्नासक्तहृदया काकिनीरूपधारिणी वराणी मन्दगमना महालावण्यसेवतिः वराणी मन्दगमना महालावण्यसेवतिः मूलाधाराम्बुजारूढा पञ्चवक्त्रास्ति संस्थिता वराणी मन्दगमना महालावण्यसेवतिः वराणी मन्दगमना महालावण्यसेवतिः अङ्कुशादिप्रहरण वरदादिनिषेविता वराणी मन्दगमना महालावण्यसेवतिः वराणी मन्दगमना महालावण्यसेवतिः मुद्गौदनासक्तचित्ता साकिन्यम्बा स्वरूपिणी वराणी मन्दगमना महालावण्यसेवतिः वराणी मन्दगमना महालावण्यसेवतिः आज्ञाचक्राब्जनिलया शुक्लवर्णा षडानना वराणी मन्दगमना महालावण्यसेवतिः वराणी मन्दगमना महालावण्यसेवतिः मज्जासंस्था हंसवती मुख्यशक्तिसमन्विता वराणी मन्दगमना महालावण्यसेवतिः वराणी मन्दगमना महालावण्यसेवतिः हरिद्रान्नैकरसिका हाकिनीरूपधारिणी वराणी मन्दगमना महालावण्यसेवतिः वराणी मन्दगमना महालावण्यसेवतिः सहस्रदलपद्मस्था सर्ववर्णोपशोभिता वराणी मन्दगमना महालावण्यसेवतिः वराणी मन्दगमना महालावण्यसेवतिः सर्वायुधधरा शुक्लसंस्थिता सर्वतोमुखी वराणी मन्दगमना महालावण्यसेवतिः वराणी मन्दगमना महालावण्यसेवतिः सर्वौदन
प्रीतचित्ता याकिन्यम्बा स्वरूपिणी मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः स्वाहा स्वधा मतिर्मेधा श्रुतिस्मृतिरनुत्तमा मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः पुण्यकीर्ति पुण्यलभ्या पुण्यश्रवणकीर्तना मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः पुलोमजाक्षिता बन्धमोचनी बन्धुरालका मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः विमर्शरूपिणी विद्या वेदाजगत्प्रसूः मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः सर्वव्याधिप्रशमनी सर्वमृत्युनिवारिणी मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः अग्रगण्या चिन्त्यरूपा कलिकल्मषनाशिनी मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः कात्यायनी कालहन्त्री कमलाक्षनिषेविता मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः ताम्बूलपूर्तमुखी दाडिमी कुसुमप्रभा मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः मृगाक्षी मोहिनी मुख्या मृडानी मित्ररूपिणी मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः नित्यतृप्ता भक्तनिधिर्नियन्त्री निखिलेश्वरी मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः मैत्र्यादिवासनालभ्या महाप्रलयसाक्षिणी मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः पराशक्तिपरानिष्ठा प्रज्ञानघनरूपिणी मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः माध्वीपानालसामत्ता मातृकावर्णरूपिणी मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः महाकैलासनिलया मृणालमृदुदोर्लता मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः महनीया दयामूर्तिर्महासाम्राज्यशालिनी मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः आत्मविद्या महाविद्या श्रीविद्या कामसेविता मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः श्रीषोडशाक्षरी विद्या त्रिकूटा कामकोटिका मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः कटाक्षकिङ्करीभूतकमलाकोटिसेविता मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः शिरस्थिता चन्द्रनिभा फालस्तेन्द्रधनुप्रभा मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः हृदयस्थान विप्रख्या त्रिकोणान्त
उत्तरदीपिका वराळी मन्दगमना महालावण्यसेवदिः वराळी मन्दगमना महालावण्यसेवदिः दाक्षायणी दैत्यहन्त्री दक्षयज्ञविनाशिनी वराळी मन्दगमना महालावण्यसेवदिः वराळी मन्दगमना महालावण्यसेवदिः दरान्दोलित दीर्घाक्षी दरहासोज्ज्वलन्मुखी वराळी मन्दगमना महालावण्यसेवदिः वराळी मन्दगमना महालावण्यसेवदिः गुरुमूर्तिर्गुणनिधिर्गोमाता गुहजन्मभूः वराळी मन्दगमना महालावण्यसेवदिः वराळी मन्दगमना महालावण्यसेवदिः देवेशी दण्डनीतिस्था दहराकाशरूपिणी वराळी मन्दगमना महालावण्यसेवदिः वराळी मन्दगमना महालावण्यसेवदिः प्रतिपन्मुख्यराकान्ततिथिमण्डलपूजिता वराळी मन्दगमना महालावण्यसेवदिः वराळी मन्दगमना महालावण्यसेवदिः कलात्मिका कलानाथा काव्यालापविनोदिनी वराळी मन्दगमना महालावण्यसेवदिः वराळी मन्दगमना महालावण्यसेवदिः सचामररमावाणी सव्यदक्षिणसेविता वराळी मन्दगमना महालावण्यसेवदिः वराळी मन्दगमना महालावण्यसेवदिः आदिशक्तिरमेयात्मा परमा पावनाकृतिः वराळी मन्दगमना महालावण्यसेवदिः वराळी मन्दगमना महालावण्यसेवदिः अनेककोटिब्रह्माण्डजननी दिव्यविग्रह वराळी मन्दगमना महालावण्यसेवदिः वराळी मन्दगमना महालावण्यसेवदिः क्लीङ्कारी केवला गुह्या कैवल्यपददायिनी वराळी मन्दगमना महालावण्यसेवदिः वराळी मन्दगमना महालावण्यसेवदिः त्रिपुरा त्रिजगद्वन्द्या त्रिमूर्ति त्रिदृशेश्वरी वराळी मन्दगमना महालावण्यसेवदिः वराळी मन्दगमना महालावण्यसेवदिः त्र्यक्षरी दिव्यगन्धाढ्या सिन्धूरतिलकाञ्चिता वराळी मन्दगमना महालावण्यसेवदिः वराळी मन्दगमना महालावण्यसेवदिः उमाशैलेन्द्रतनया गौरी गन्धर्वसेविता वराळी मन्दगमना महालावण्यसेवदिः वराळी मन्दगमना महालावण्यसेवदिः विश्वगर्भा स्वर्णगर्भा वरदा वागदीश्वरी वराळी मन्दगमना महालावण्यसेवदिः वराळी मन्दगमना महालावण्यसेवदिः ध्यानगम्या परिच्छेद्या ध्यानदा ज्ञानविग्रह वराळी मन्दगमना महालावण्यसेवदिः वराळी मन्दगमना महालावण्यसेवदिः सर्ववेदान्तसंवेद्या सत्यानन्दस्वरूपिणी वराळी मन्दगमना महालावण्यसेवदिः वराळी मन्दगमना महालावण्यसेवदिः लोपामुद्राचिता लीला क्षुब्धब्रह्माण्डमण्डला वराळी मन्दगमना महालावण्यसेवदिः वराळी मन्दगमना महालावण्यसेवदिः अदृश्यादृश्यरहिता विज्ञात्री वेद्यवज्जिता वराळी मन्दगमना महालावण्यसेवदिः वराळी मन्दगमना महालावण्यसेवदिः योगिनी योगदा योग्या योगानन्दायुगन्धरा वराळी मन्दगमना महालावण्यसेवदिः वराळी मन्दगमना महालावण्यसेवदिः इच्छाशक्ति ज्ञानशक्ति
क्रियाशक्तिस्वरूपिणी वराणी मन्दगमना महालावण्यसेवदिः वराणी मन्दगमना महालावण्यसेवदिः सर्वाधारा सुप्रतिष्ठा सतसद्रूपधारिणी वराणी मन्दगमना महालावण्यसेवदिः वराणी मन्दगमना महालावण्यसेवदिः अष्टमूर्तिरजा जैत्री लोकयात्रा विधायिनी वराणी मन्दगमना महालावण्यसेवदिः वराणी मन्दगमना महालावण्यसेवदिः एकाकिनी भूमरूपा निद्वैताद्वैतवज्जिता वराणी मन्दगमना महालावण्यसेवदिः वराणी मन्दगमना महालावण्यसेवदिः अन्नदावसुधा वृद्धा ब्रह्मात्यैक्यस्वरूपिणी वराणी मन्दगमना महालावण्यसेवदिः वराणी मन्दगमना महालावण्यसेवदिः बृहती ब्राह्मणी ब्राह्मी ब्रह्मानन्दावलिप्रिया वराणी मन्दगमना महालावण्यसेवदिः वराणी मन्दगमना महालावण्यसेवदिः भाषारूपा बृहत्सेना भावा भावविविदिता वराणी मन्दगमना महालावण्यसेवदिः वराणी मन्दगमना महालावण्यसेवदिः सुखाराध्या शुभकरी शोभना सुलभागतिः वराणी मन्दगमना महालावण्यसेवदिः वराणी मन्दगमना महालावण्यसेवदिः राजराजेश्वरी राज्यदाहिनी राज्यवल्लभा वराणी मन्दगमना महालावण्यसेवदिः वराणी मन्दगमना महालावण्यसेवदिः राजत्कृपा राजपीठनिवेशितनिजाश्रिता वराणी मन्दगमना महालावण्यसेवदिः वराणी मन्दगमना महालावण्यसेवदिः राज्यलक्ष्मी कोशनाथा चतुरङ्गबलीश्वरी वराणी मन्दगमना महालावण्यसेवदिः वराणी मन्दगमना महालावण्यसेवदिः साम्राज्यदायिनी सत्यसन्धा सागरमेखला वराणी मन्दगमना महालावण्यसेवदिः वराणी मन्दगमना महालावण्यसेवदिः दीक्षिता दैत्यशमनी सर्वलोकवशङ्करी वराणी मन्दगमना महालावण्यसेवदिः वराणी मन्दगमना महालावण्यसेवदिः सर्वार्थदात्री सावित्री सच्चिदानन्दरूपिणी वराणी मन्दगमना महालावण्यसेवदिः वराणी मन्दगमना महालावण्यसेवदिः देशकाला परिच्छिन्ना सर्वगा सर्वमोहिनी वराणी मन्दगमना महालावण्यसेवदिः वराणी मन्दगमना महालावण्यसेवदिः सरस्वती शास्त्रमयी गुहाम्बा गुह्यरूपिणी वराणी मन्दगमना महालावण्यसेवदिः वराणी मन्दगमना महालावण्यसेवदिः सर्वोपाधिविर्मुक्ता सदा शिवपतिव्रता वराणी मन्दगमना महालावण्यसेवदिः वराणी मन्दगमना महालावण्यसेवदिः सम्प्रदायेश्वरी साध्वी गुरुमण्डलरूपिणी वराणी मन्दगमना महालावण्यसेवदिः वराणी मन्दगमना महालावण्यसेवदिः कुलोत्तीर्णा भगाराध्या माया मधुमतीमही वराणी मन्दगमना महालावण्यसेवदिः वराणी मन्दगमना महालावण्यसेवदिः गणाम्बा गुह्यकाराध्या कोमलाङ्गी गुरुप्रिया वराणी मन्दगमना महालावण्यसेवदिः वराणी मन्दगमना महालावण्यसेवदिः स्वतन्त्रा सर्वतन्त्रेसी दक्षिणामूर्तिरूपिणी वराणी मन्दगमना महालावण्यसेवदिः
महालावण्यसेवदिः वराळीमन्दगमना महालावण्यसेवदिः सनकादिसमाराध्या शिवज्ञानप्रदायिनी वराळीमन्दगमना महालावण्यसेवदिः वराळीमन्दगमना महालावण्यसेवदिः चित्कलानन्दकलिका प्रेमरूपा प्रियङ्करी वराळीमन्दगमना महालावण्यसेवदिः वराळीमन्दगमना महालावण्यसेवदिः नामपारायणप्रीतानन्दिविद्यानटेश्वरी वराळीमन्दगमना महालावण्यसेवदिः वराळीमन्दगमना महालावण्यसेवदिः मिथ्या जगदधिष्ठाना मुक्तिदा मुक्तिरूपिणी वराळीमन्दगमना महालावण्यसेवदिः वराळीमन्दगमना महालावण्यसेवदिः लास्यप्रिया लयकरी लज्जारम्भादिवन्दिता वराळीमन्दगमना महालावण्यसेवदिः वराळीमन्दगमना महालावण्यसेवदिः भवदावसुधा वृष्टिः पापारण्यतवानला वराळीमन्दगमना महालावण्यसेवदिः वराळीमन्दगमना महालावण्यसेवदिः दौर्भाग्यतूलवातूलादराध्वान्तरविप्रभा वराळीमन्दगमना महालावण्यसेवदिः वराळीमन्दगमना महालावण्यसेवदिः भाग्याब्धिचन्द्रिका भक्तचित्तकेकिघना घना वराळीमन्दगमना महालावण्यसेवदिः वराळीमन्दगमना महालावण्यसेवदिः रोगपर्वतदम्भोळिमृत्युदारुकुठारिका वराळीमन्दगमना महालावण्यसेवदिः वराळीमन्दगमना महालावण्यसेवदिः महेश्वरी महाकाली महाग्रासा महासना वराळीमन्दगमना महालावण्यसेवदिः वराळीमन्दगमना महालावण्यसेवदिः अपर्णा चण्डिका चण्डमुण्डा शरणिशूदिनी वराळीमन्दगमना महालावण्यसेवदिः वराळीमन्दगमना महालावण्यसेवदिः क्षरक्षरात्मिका सर्वलोकेशी विश्वधारिणी वराळीमन्दगमना महालावण्यसेवदिः वराळीमन्दगमना महालावण्यसेवदिः त्रिवर्गधात्री सुभगा त्र्यम्बका त्रिगुणात्मिका वराळीमन्दगमना महालावण्यसेवदिः वराळीमन्दगमना महालावण्यसेवदिः स्वर्गापवर्गदा शुद्धा जपा पुष्पनिभाकृतिः वराळीमन्दगमना महालावण्यसेवदिः वराळीमन्दगमना महालावण्यसेवदिः ओजोवती द्युतिधरा यज्ञरूपा प्रियव्रता वराळीमन्दगमना महालावण्यसेवदिः वराळीमन्दगमना महालावण्यसेवदिः दुराराध्या दुरादर्शा पाटली कुसुमप्रिया वराळीमन्दगमना महालावण्यसेवदिः वराळीमन्दगमना महालावण्यसेवदिः महती मेरुनिलया मन्दारकुसुमप्रिया वराळीमन्दगमना महालावण्यसेवदिः वराळीमन्दगमना महालावण्यसेवदिः वीराराध्या विराड्रूपा विरजा विश्रुतोमुखी वराळीमन्दगमना महालावण्यसेवदिः वराळीमन्दगमना महालावण्यसेवदिः प्रत्यग्रूपा पराकाशा प्रणदा प्राणरूपिणी वराळीमन्दगमना महालावण्यसेवदिः वराळीमन्दगमना महालावण्यसेवदिः मार्ताण्डभैरवाराध्या मन्त्रिणी न्यस्य राज्यदू
मराळीमन्दगमना महालावण्यसेवदिः मराळीमन्दगमना महालावण्यसेवदिः त्रिपुरेशी जयत्सेना निस्त्रैगुण्यापरापरा मराळीमन्दगमना महालावण्यसेवदिः मराळीमन्दगमना महालावण्यसेवदिः सत्यज्ञानानन्दरूपा सामरस्य परायणा मराळीमन्दगमना महालावण्यसेवदिः मराळीमन्दगमना महालावण्यसेवदिः कपर्दिनी कलामाला कामदुःकामरूपिणी मराळीमन्दगमना महालावण्यसेवदिः मराळीमन्दगमना महालावण्यसेवदिः कलानिधिः काव्यकला रसज्ञा रससेवदिः मराळीमन्दगमना महालावण्यसेवदिः मराळीमन्दगमना महालावण्यसेवदिः पुष्टा पुरातना पूज्या पुष्करा पुष्करेक्षणा मराळीमन्दगमना महालावण्यसेवदिः मराळीमन्दगमना महालावण्यसेवदिः परञ्ज्योतिः परन्धाम परमाणुपरात्परा मराळीमन्दगमना महालावण्यसेवदिः मराळीमन्दगमना महालावण्यसेवदिः पाशहस्ता पाशहन्त्री परमन्त्रविभेदिनी मराळीमन्दगमना महालावण्यसेवदिः मराळीमन्दगमना महालावण्यसेवदिः मूर्ता मूर्ता नित्यतृप्ता मुनिमानसहंसिका मराळीमन्दगमना महालावण्यसेवदिः मराळीमन्दगमना महालावण्यसेवदिः सत्यव्रता सत्यरूपा सर्वान्तर्यामिनी सती मराळीमन्दगमना महालावण्यसेवदिः मराळीमन्दगमना महालावण्यसेवदिः ब्रह्माणी ब्रह्मजननी बहुरूपा बुधार्चिता मराळीमन्दगमना महालावण्यसेवदिः मराळीमन्दगमना महालावण्यसेवदिः प्रसवित्री प्रचण्डाज्ञा प्रतिष्ठा प्रकटाकृतिः मराळीमन्दगमना महालावण्यसेवदिः मराळीमन्दगमना महालावण्यसेवदिः प्राणीश्वरी प्रणदात्री पञ्चासपीठरूपिणी मराळीमन्दगमना महालावण्यसेवदिः मराळीमन्दगमना महालावण्यसेवदिः विशृङ्खला विविक्तस्था वीरमाता वियत्प्रसूः मराळीमन्दगमना महालावण्यसेवदिः मराळीमन्दगमना महालावण्यसेवदिः मुकुन्दा मुक्तिनिलया मूलविग्रहरूपिणी मराळीमन्दगमना महालावण्यसेवदिः मराळीमन्दगमना महालावण्यसेवदिः भावज्ञा भवरोगग्नी भवचक्रप्रवर्तिनी मराळीमन्दगमना महालावण्यसेवदिः मराळीमन्दगमना महालावण्यसेवदिः छन्दस्सारा शास्त्रसारा मन्त्रसारा तलोदरी मराळीमन्दगमना महालावण्यसेवदिः मराळीमन्दगमना महालावण्यसेवदिः उदारकीर्तिरुद्दाम वैभवा वर्णरूपिणी मराळीमन्दगमना महालावण्यसेवदिः मराळीमन्दगमना महालावण्यसेवदिः जन्ममृत्युजरा तप्तजनविश्रान्तिदायिनी मराळीमन्दगमना महालावण्यसेवदिः मराळीमन्दगमना महालावण्यसेवदिः सर्वोपनिषदुत्कृष्टा शान्त्यतीतकलात्मिका मराळीमन्दगमना महालावण्यसेवदिः मराळीमन्दगमना महालावण्यसेवदिः गम्भीरा गगनान्तस्था गर्विता गानलोलुपा मराळीमन्दगमना महालावण्यसेवदिः मराळीमन्दगमना महालावण्यसेवदिः कल्पनारहिता काष्ठा कान्ता कान्ताद्धविग्रहा मराळीमन्दगमना
मन्दगमना महालावण्यसेवदिः मराळीमन्दगमना महालावण्यसेवदिः कार्यकारणनिर्मुक्ता कामकेलितरङ्गिता मराळीमन्दगमना महालावण्यसेवदिः मराळीमन्दगमना महालावण्यसेवदिः कनत्कनकताटङ्कालीला विग्रहधारिणी मराळीमन्दगमना महालावण्यसेवदिः मराळीमन्दगमना महालावण्यसेवदिः अजाक्षयविनिर्मुक्ता मुग्धा क्षिप्रप्रसादिनी मराळीमन्दगमना महालावण्यसेवदिः मराळीमन्दगमना महालावण्यसेवदिः अन्तर्मुखसमाराध्या बहिर्मुखसुदुर्लभा मराळीमन्दगमना महालावण्यसेवदिः मराळीमन्दगमना महालावण्यसेवदिः त्रयी त्रिवर्गनिलया त्रिस्था त्रिपुरमालिनी मराळीमन्दगमना महालावण्यसेवदिः मराळीमन्दगमना महालावण्यसेवदिः निरामया निरालम्बा स्वात्मा रामा सुधाश्रुतिः मराळीमन्दगमना महालावण्यसेवदिः मराळीमन्दगमना महालावण्यसेवदिः संसारपङ्कनिर्मग्नसमुद्धरणपण्डिता मराळीमन्दगमना महालावण्यसेवदिः मराळीमन्दगमना महालावण्यसेवदिः यज्ञप्रिया यज्ञकर्त्री यजमानस्वरूपिणी मराळीमन्दगमना महालावण्यसेवदिः मराळीमन्दगमना महालावण्यसेवदिः धर्माधारा धनाध्यक्षा धनधान्यविवद्दिनी मराळीमन्दगमना महालावण्यसेवदिः मराळीमन्दगमना महालावण्यसेवदिः विप्रप्रिया विप्ररूपा विश्वभ्रमणकारिणी मराळीमन्दगमना महालावण्यसेवदिः मराळीमन्दगमना महालावण्यसेवदिः विश्वग्रासा विद्रुमाभा वैष्णवी विष्णुरूपिणी मराळीमन्दगमना महालावण्यसेवदिः मराळीमन्दगमना महालावण्यसेवदिः अयोनिर्योनिनिलया कूटस्था कुलरूपिणी मराळीमन्दगमना महालावण्यसेवदिः मराळीमन्दगमना महालावण्यसेवदिः वीरगोष्ठिप्रिया वीरा नैष्कम्यानादरूपिणी मराळीमन्दगमना महालावण्यसेवदिः मराळीमन्दगमना महालावण्यसेवदिः विज्ञानकलना कल्या विदग्धा वैन्दवासना मराळीमन्दगमना महालावण्यसेवदिः मराळीमन्दगमना महालावण्यसेवदिः तत्त्वाधिका तत्त्वमयी तत्त्वमर्धस्वरूपिणी मराळीमन्दगमना महालावण्यसेवदिः मराळीमन्दगमना महालावण्यसेवदिः सामगानप्रिया सौम्या सदाशिवकुटुम्बिनी मराळीमन्दगमना महालावण्यसेवदिः मराळीमन्दगमना महालावण्यसेवदिः सव्यापसव्यमार्गस्था सर्वापद्विनिवारिणी मराळीमन्दगमना महालावण्यसेवदिः मराळीमन्दगमना महालावण्यसेवदिः स्वस्था स्वभावमधुरा धीरा धीरसमच्चिता मराळीमन्दगमना महालावण्यसेवदिः मराळीमन्दगमना महालावण्यसेवदिः चैतन्यार्घ्यसमाराध्या चैतन्यकुसुमप्रिया मराळीमन्दगमना महालावण्यसेवदिः मराळीमन्दगमना महालावण्यसेवदिः
सदोदिता सदा तुष्टा तरुणादित्यपाटला मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः दक्षिणा दक्षिणाराध्या दरस्मेरमुखाम्बुजा मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः कौलिनी केवलानर्घ्यकैवल्यपददायिनी मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः स्तोत्रप्रिया स्तुतिमती श्रुतिसंस्तुतवैभवा मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः मनस्विनी मानवती महेशी मङ्गलाकृतिः मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः विश्वमाता जगद्धात्री विशालाक्षी विरागिनी मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः प्रगल्भा परमोदारा परामोदा मनोमयी मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः व्योमकेशी विमानस्था वज्रिणी वामकेश्वरी मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः पञ्चयज्ञप्रिया पञ्चप्रेतपञ्चादिशायिनी मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः पञ्चमी पञ्चभूतेशी पञ्चसङ्ख्योपचारिणी मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः शाश्वती शाश्वतैश्वर्या सर्वदा सर्वमोहिनी मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः धराधरसुता धन्या धर्मिणी धर्मवर्धिनी मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः लोकातीता गुणातीता सर्वातीता क्षमात्मिका मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः बन्धूककुसुमप्रख्या बाला लीला विनोदिनी मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः सुमङ्गली सुखकरी सुवेशाढ्या सुवासिनी मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः सुवासिन्यच्छनप्रीता शोभना शुद्धमानसा मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः बिन्दुतर्पणसन्तुष्टा पूर्वजा त्रिपुराम्बिका मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः दशमुद्रा समाराध्या त्रिपुरा श्रीवशङ्करी मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः ज्ञानमुद्रा ज्ञानगम्या ज्ञानज्ञेयस्वरूपिणी मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः योनिमुद्रा त्रिकण्डेसी त्रिगुणाम्बा त्रिकोणगा मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः अनघा अद्भुतचारित्रा वाञ्छितार्थप्रदायिनी मराळी मन्दगमना महालावण्यसेवदिः मराळी मन्दगमना महालावण्यसेवदिः अभ्यासातिशयज्ञाता षडद्वातीतरूपिणी मराळी मन्दगमना
मराळीमन्दगमना महालावण्यसेवदिः मराळीमन्दगमना महालावण्यसेवदिः अव्याजकरुणामूर्तिरज्ञानध्वान्तदीपिका मराळीमन्दगमना महालावण्यसेवदिः मराळीमन्दगमना महालावण्यसेवदिः आबालकोपविदिता सर्वानुल्लङ्घ्य शासना मराळीमन्दगमना महालावण्यसेवदिः मराळीमन्दगमना महालावण्यसेवदिः श्रीचक्रराजनिलया श्रीमत्त्रिपुरसुन्दरी मराळीमन्दगमना महालावण्यसेवदिः मराळीमन्दगमना महालावण्यसेवदिः श्रीशिवा शिवशक्त्यैकरूपिणी ललिताम्बिका मराळीमन्दगमना महालावण्यसेवदिः